हयग्रीवः शिरः पातु ललाटं चन्द्रमध्यकः शास्त्रदृष्टिदृशौ पादु सप्तब्रह्मात्मकः श्रुति हयग्रीवाय नमः हयवतनाय नमः क्राणं कन्तात्मकः पादु वचनं यज्ञसम्भवः जिह्वां वागीश्वरः पादु मुकुन्दो दन्तसंहतिः हयग्रीवाय नमः हयवतनाय नमः औष्ठं ब्रह्मात्मकः पादु पादु नारायणोदरं शिवात्मा शिबुखं पादु कपोलौ कमलाप्रभुः हयग्रीवाय नमः हयवतनाय नमः विद्यात्मा पीठकं पातु कण्ठं नाथात्मको मम भुजौ चतुर्भुजः पादु करो दैत्येन्द्रमर्दनः